अद्य विशेषोपन्यासः आयोजितः वर्तते। कार्यक्रमार्थं सर्वेषां स्वागतम्। आदौ दीपज्वालनेन कार्यक्रमस्य उद्घाटनं भवति। दीपं प्रज्वालयति शुभा भगिनी। शुभा भगिनी। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः शुभा भगिनी। कार्यक्रमेऽस्मिन् अभ्यागतरूपेण आगतः अस्ति श्री एच्.वी. नागराजराव महोदयः। ससन्तोषेण अत्र विचारान् उपस्थापयितुम् अङ्गीकृतवते श्री एच्.वी. नागराजराव महोदयाय आदौ सप्रणामं स्वागतं व्याहरामि। कार्यक्रमस्य प्रसारणं कुर्वन्तः सन्ति अस्माकं मैसूर भागस्य संस्कृतभारत्याः कार्यकर्तारः। तेभ्यः अपि हार्दं स्वागतं व्याहरामि। अत्र बहवः ज्येष्ठाः संस्कृताभिमानिनः कार्यकर्तारः सन्ति। तेभ्यः अपि अहं सविनयं स्वागतं व्याहृत्य मुख्यवक्तुः श्री नागराजवर्यस्य परिचयं कारयितुं श्री किरण भट्ट महोदयम् आह्वयामि। श्री किरण भट्ट महोदयः राष्ट्रीय संस्कृत विश्वविद्यापीठे शोधकार्यं कुर्वन् अस्ति। संस्कृतभारत्याः सक्रियकार्यकर्ता अस्ति। तिरुपतौ सः आचार्य एच्.वी. नागराजराव वर्याणां शतककाव्येषु साहित्यिकी दृष्ट्या विमर्शनात्मकम् अध्ययनम् इत्यस्मिन् विषये एव सः शोधकार्यं कुर्वन् अस्ति। अतः सः एव महोदयं परिचययितुं समर्थः इति भावयामि। किरण भट्ट महोदय स्वागतम्। नमामि सर्वान्। महोदय नमस्कारः। नागराजराव महोदयस्य परिचयं वयं कर्तुं गच्छामः चेत् आदिनम् अपेक्षते। महोदयस्य परिचयार्थम् एकः ग्रन्थः एव भविष्यति। अहं किञ्चित् ईषत् प्रयत्नं करोमि। समयानुगुणं महोदयस्य परिचयं कर्तुम् अहं प्रयत्नं करोमि। अनवरतमलङ्कार सरस्वती रससार सरसी विराजमान पंडितवर सरोजेषु अन्यतमः नागराजराव महोदयः। एच्.वी. नागराजराव वर्यस्य जन्म सेप्टेम्बर् मासस्य 10मे दिनाङ्के 24,990 वर्षे सोमेनहल्ली इति नाम्नी ग्रामे कोलार नामके जनपदे कर्नाटकराज्ये अभवत्। स्थैर्य लक्ष्मम्म वेंकटनारायण दंपत्योः गृहे जन्म प्राप्तवान् नागराजराव महोदयः। प्राथमिक शिक्षणं ग्रामे एव प्राप्य उच्च शिक्षणं प्राप्तुं गुडिबन्दे इति स्थानं प्रति प्रस्थितः नागराजराव महोदयः। 850-90 वर्षे एन्.वि. अनन्तरामय्य इति गुरुणा संस्कृत अध्ययन विषये प्रोत्साहनं प्राप्य नागराजराव महोदयः मैसूरु नगरं प्रति संस्कृत अध्ययनार्थं तत्कालीन महाराजस्य महाविद्यालयं प्रविष्टः। सः महाभागः तस्मिन् विश्वविद्यालये व्याकरणशास्त्रं तथैव अलङ्कारशास्त्रम् अधीत्य विद्वत् उत्तमा इति परीक्षायां सर्वोत्तमान् अंकान् च प्राप्य शास्त्रद्वये अपि प्रथमश्रेण्याम् उत्तीर्णतां प्रापत्। एवमेव 1790 वर्षे अमेरिका देशं प्रति गत्वा एशिया स्थित भाषाणां विषये
द्वादशशततमे वर्षे एषः HV नागराजराव वर्यः उत्तमप्रबन्धनलेखनार्थं शेखावती संस्कृतविश्वविद्यालये महर्षि व्यासः इति प्रशस्तिना गौरवान्वितः। एवमेव एषः स्वर्णवल्ली मठेनापि षडधिकद्विसहस्रशततमे वर्षे काव्यशास्त्रविचक्षणः इति बिरुदेन सम्मानितः विराजते। तथैव HV नागराजराव वर्यः कन्नडकविना SL भैरप्प महोदयेन लिखितायाः सार्थ इति कादम्बर्याः संस्कृतभाषायाम् अनुवादं कृत्वा सुधर्मा इति प्रकाशनद्वारा प्रकाशितवान् वर्तते। एतत् कार्यसम्पादने केन्द्रसाहित्य अकादमी इत्यतः पुरस्कृतः अपि अस्ति। तथा च अतिथि उपन्यासकेन चिकागो विश्वविद्यालये कार्यम् अकारी नागराजराव वर्यः। एवमेव नागराजराव वर्यः विद्यार्थिदशायां सर्वासु संस्कृतस्पर्धासु भागं गृहीतवान्। तथा यथा वाराणस्यां, देहली नगरे एवमेव भिन्नभिन्नस्थानेषु स्पर्धायां भागग्रहणं कृतवान्। स्वर्णपदकैः अपि विभूषितः महोदयः। साहित्यस्पर्धायाम् अर्थात् साहित्यभाषणस्पर्धायाम्, अन्त्याक्षर्यां, समस्यास्फूर्तौ इत्यादिषु स्पर्धासु महोदयः भागं गृहीतवान्। लेखकः विशेषप्रतिभान्वितः महाभागः नागराजराव वर्यः तथैव साम्प्रतिके काले प्रयोजनरहितानां विषयाणां विषये अपि लिखितवान् अस्ति। मैसूरु अनुसन्धानकेन्द्रे महोदयः शोधकार्यकर्तृरूपेणापि कार्यं कृत्वा विविधासु लिपिषु स्थितानां ग्रन्थानाम् अनुवादं कृत्वा जनसामान्यानां कृते साहाय्यम् अकार्षि। उपसम्पादकरूपेणापि नागराजराव वर्यः कार्यं चकार। प्राचीन भारत सनातन साहित्य योजना कार्यक्षेत्रेपि साहित्य अकादमी द्वारापि कार्यं महोदयः कृतवान्। तत्र 1997-96 एवमेव 2001 मध्ये महोदय तत्र कार्यं कृतवान्। एवमेव 2003-2004 वर्षे चिकागो विश्वविद्यालयेन आहूतः महाभागोऽयं संस्कृतपाठनार्थम् उपन्यासकरूपेण। उन्नतशिक्षणप्रदानार्थं जिब्रूति विश्वविद्यालयेनापि महाभागः नागराजराव वर्यः समाहूतो आसीत्। एवमेव प्राचीनग्रन्थानां, काव्यानां, कृतीनां च विषये बहूनि व्याख्यानानि लिखितवान् महोदयः। तत्र महोदयस्य प्रसिद्धनाटकत्रयं वर्तते। विदुलापुत्रीयं, समुद्यता, दम्पत्या कलहः इति। एवमेव महोदयस्य बहवः ग्रन्थाः सन्ति। तत्र महोदयस्य शतककाव्यानि अपि सन्ति। तेषां नामानि वक्तुं गच्छामश्चेत् महान् समयः भवति। बहून् ग्रन्थान् महोदयः लिखितवान् अस्ति। एवमेव HM नामकेन कन्नडकविना लिखितस्य नम्म मनेय दीप इति रचनायाः संस्कृते अस्माकं गृहस्य दीपः इति शीर्षकत्वेन सम्पूर्णकृतेः अनुवादः कृतः अनेन विदुषा। एवमेव पञ्चानां लघुकथानाम् अपि अनुवादः कृतः प्रेमचन्द्रकवेः विपञ्चिका इति नाम्ना। विपञ्चिका इति। वरदराजस्तवः अप्पय्यदीक्षितमहोदयानाम्। एवमेव रामायणसारसङ्ग्रहः, तदनन्तरं भावनालहरी, वर्णनान्वेषणम्, एवम् अन्येषां इतोपि एकम् अस्ति शिवपादादिकेशान्तरस्तोत्रम् इति शङ्कराचार्याणाम्। एतेषां तत्र महोदयः अनुवादं कृतवान् अस्ति। एवमेव मैसूरुनगरे संस्कृतभाषायाः सेवार्थं सुधर्मा इति दैनिकपत्रिकायाः प्रमुखसम्पादकरूपेण
महोदयेन बहवो ग्रन्थाः तत्र प्रकाशिताः सन्ति। उदाहरणार्थं महोदयस्य तत्र कथालहरी, विचारलहरी, दृष्टान्तशतकं, दुर्जनशतकं, एवमेव नागराजशतकम्, अर्थान्तरन्यासशतकं, रामचन्द्रशतकं, कलिविमर्शनशतकम्, एवमेव भिन्नभिन्नग्रन्थानां तत्र प्रकाशनम् अभवत्। एवमेव महोदयः संस्कृतस्य प्रसारार्थं महोदयः बहून् कार्यान् कृतवान्। एवमेव बहूनां ग्रन्थानाम् अपि महोदयः लेखनम् अपि कृतवान्। तत्र अहम् एकस्य उल्लेखं कर्तुम् इच्छामि। नाम यथा महोदयस्य काव्यरचनाशैली, ग्रन्थरचनाशैली कथमस्ति, कथं जनाः सरलतया अवगन्तुं शक्नुयुः इति अहम् एकं दृष्टान्तशतकात् एकमेव श्लोकम् अथवा सुभाषितं वा स्वीकृत्य अहम् उदाहरणं दातुम् इच्छामि। ग्रन्थालये कर्म कुर्वन् शास्त्रज्ञानं न विन्दते, सूते मग्ना सा दर्वी न स्वादयति तद्रसम् इति। एनं श्लोकं वयं यदा पठामः झटिति एतस्य अवगमनं भवति अस्माकं। यथा तथा सः महोदयः लिखितवान्, तस्य शैली अपि तथा सरला अस्ति। झटिति वयं काव्यस्य वा भवतु, तस्य ग्रन्थस्य वा भवतु, कवेः भावार्थं वयं स्वीकर्तुं शक्नुमः। एवमेव महोदयस्य बहवः तत्र श्लोकाः सन्ति, एवमेव सुभाषितानि सन्ति। साम्प्रतिककाले यद् अस्ति तस्य उदाहरणं स्वीकृत्य अस्माकं व्यवहारः कथं स्यात् इति प्रदर्शयन् महोदयः तत्र बहूनां श्लोकानां वा भवतु, सुभाषितानां वा भवतु, तत्र रचनां कृतवान्। यथा निन्दास्तुतिशतकं, तत्र तु प्रथमः श्लोकः भवति, निन्दा भवति, द्वितीये श्लोके किं भवति, तस्य स्तुतिः भवति। एवमेव अर्थान्तरन्यासशतके अपि तथैव अस्ति, तथैव सज्जनदुर्जनशतके अपि तथैव अस्ति। उत्तमतया तत्र श्लोकानां निर्वहणं नाम लेखनं वा, तेषां रचना वा भवतु, विषयस्य प्रस्तुतिः वा भवतु, कश्चित् बुद्धिः अपि नाम मन्दबुद्धिः अपि तद् ज्ञातुं शक्नुयात्, तथास्ति महोदयस्य शैली। अयं महोदयः आधुनिककविः इति वयं वक्तुं शक्नुमः। नाम प्राचीनकवयः बहून् ग्रन्थान् लिखितवन्तः। एतस्य महोदयस्य यदा वयं तुलनां कुर्मः, महोदयस्य रचनाशैली सरला अस्ति, पुनश्च विषयं झटिति नाम झटिति तद् पठनेन एव वयम् अवगन्तुं शक्नुमः। तथा अस्ति महोदयस्य लेखनशैली, काव्यानां लेखनशैली अस्ति। एवमेव महोदयः बहून् नाम तत्र उपाधि बहून् प्राप्तवान् अस्ति महोदयः। अहं तु महोदयस्य परिचयम् एतावदेव कर्तुं शक्तवान्। महोदयस्य परिचयः एवं वयं परिचयं कुर्वन्तः गच्छामः बहु भवति। समयस्य अभावात् अहम् एतावदेव कृत्वा नमामि, विरमामि। धन्यवादाः किరణ್ महोदय। इदानीं एच्.वी. नागराजराव महोदयः पण्डितराज जगन्नाथस्य विषये उपन्यासं करोतु इति प्रार्थयामि। प्रणमामि। सर्वज्ञं तदहं वन्दे परञ्ज्योतिस्तमोपहं प्रवृत्तायन्मुखाद्देवी सर्वभाषा सरस्वती चतुर्मुखमुखाम्भोजवनहं सवधूर्मम मानसे रमतां नित्यं सर्वशुक्ला सरस्वती। भोः संस्कृतमधुरिमगृहीतहृदयाः अनेकविध गद्य पद्य हृद्य रचनासु पाण्डित्यं प्राप्तवन्तः। नानाविध साहिती निर्माण चणाः विचक्षणाः तत्कृपा पात्रीभूताः छात्रवर्गाः भवतां समेषां पुरस्तात् देववाण्यां यत्किञ्चित् वक्तुं नितान्तम् उत्सहते चेतः। तत्रापि पंडितराजस्य जगन्नाथस्य विषये
यदा वक्तव्यं तदा वक्तुः शक्तिः स्वयं द्विगुणा त्रिगुणा दशगुणा वा भवति। तादृशः महान् कविः, तादृशः चिन्तकः लोके एतादृशाः अतीव विरलाः। केनचित् कथ्यते न ह्येकस्मिन् अतिशयवतां सन्निपातो गुणानां सूते कश्चित् कनकमुपलः तत्परीक्षाक्षमोऽन्यः कश्चिद् वाचो रचयितुमलं मरुष्टुमेव अपरस्तां कल्याणी ते मतिरुभयथा विस्मयं नस्तनोति। लोके किं पश्यामः? विधिः ब्रह्मा सर्वान् गुणान् एकस्मिन् मनुष्ये न निदधाति। तत्र एकम् अत्र एकम् इति सः वितरति। तस्मात् न हि एकस्मिन् अतिशयवतां सन्निपातो गुणानाम्। उदाहरणं ददाति। सूते कश्चित् कनकमुपलः, कश्चन अश्मा कश्चन उपलः कनकं प्रसूते, कनकं जनयति, तत्र कनकं लभ्यते तादृशे पाषाणे। किन्तु कनकस्य शुद्धत्वं कियत् इति परीक्षा कर्तव्या चेत् तदा अन्यदेव उपलं, निकषोपलं तत्र अपेक्षामहे। निकषोपलः सुवर्णं जनयितुं न शक्तः, किन्तु परीक्षते। यः उपलः कनकं जनयति सः परीक्षां कर्तुं न जानाति। एवमेव मनुष्येष्वपि कश्चिद् वाचो रचयितुमलं, कश्चन श्रेष्ठः कविर्भवति, तत्परीक्षाक्षमः अन्यः, विमर्शनशक्तिः अन्या, सर्जनशक्तिः अन्या, सृष्टिशक्तिः अन्या, विमर्शनशक्तिः अन्या। किन्तु हे जगन्नाथ, त्वयि उभयमपि वर्तते। कल्याणीते मतिरुभयथा विस्मयं न स्तनोति, अस्माकं विस्मयं जनयति इति जगन्नाथं प्रति कथ्यते। एतादृशः जगन्नाथः दाक्षिणात्यः, भारतदेशस्य आन्ध्रप्रदेशे अयं जगन्नाथः बभूव। तत्र राजमहेन्द्रपुरं, राजमन्द्री इति कथ्यते, तादृशं नगरं वर्तते। तस्य समीपे एकः ग्रामः, इदानीं तं मुङ्गण्ड इति वदन्ति। मुनिखण्डम् इति संस्कृतनाम। तस्मिन् ग्रामे अयं जगन्नाथः जातः। तत् जन्मग्राम। तत्र 15 वर्षेभ्यः प्राक् जगन्नाथस्य विषये महान् उत्सवः जातः। तत्र उद्घाटनार्थम् अहम् आहूतः। अहं तत्र गतवान्, जगन्नाथस्य उत्सवम् उद्घाटयितुं तत्र गतवान्। मुङ्गण्डग्रामं संस्कृतविद्यापीठेन, राष्ट्रीयसंस्कृतविद्यापीठेन सः उत्सवः तत्र आयोजितः आसीत्। तत्र इदानीमपि जगन्नाथवंशजाः वर्तन्ते। अतीव गर्वेण, अतीव अभिमानेन वयं जगन्नाथस्य वंशे जाताः इति वदन्ति। तेषां कविताशक्तिः वर्तते वा न वा इति अन्यः विषयः। किन्तु वयं तादृशे वंशे जाताः इति ते इदानीमपि कथयन्ति। तत्र दिनत्रयम् उषित्वा अहं कार्यक्रमान् अद्राक्षम्। तादृशः जगन्नाथः प्रायः 17 शतमाने बभूव इति अनुमिनुमः। किमर्थमिति चेत् तेन भट्टोजिदीक्षितस्य, अप्पय्यदीक्षितस्य च
ग्रन्थानां खण्डनं कृतं। केन कारणेन तस्य अप्पय्यदीक्षिते वा भट्टोजीदीक्षिते वा कोपः इति वयं न जानीमः, किन्तु तद्विषये सर्वदा तस्य अरुणं चक्षुः पतत्येव। तादृशः अयं जगन्नाथः। अस्य जगन्नाथस्य विशेषः कः इति चेत् बिरुदः पंडितराज इति वर्तते। पंडितराजः जगन्नाथः इति एतादृशी पंडितराजसंज्ञा तस्मै भारतचक्रवर्तिना तदानीन्तनेन चक्रवर्तिना शाहजहानेन दत्ता। स्वयं शाहजहानः अस्य पाण्डित्यं दृष्ट्वा अस्य कवितायाः माधुर्यं ज्ञात्वा अतीव सन्तुष्टः तस्मै एतादृशं बिरुदं दत्तवान् इति शृणुमः। अस्य अध्ययनम् अधिकतया वाराणस्याम् अभूत्। अस्य पितुः नाम पेरुभट्टः इति, मातुः नाम लक्ष्मी इति। एतत् कथं ज्ञायते इति चेत् रसगंगाधराख्यः अस्य मुख्यग्रन्थः। तस्मिन् रसगंगाधरे तेन स्वयं लिख्यते श्रीमज्ञानेन्द्रभिक्षोरधिगतसकलब्रह्मविद्याप्रपञ्चः काणादीराक्षपादीरपि गहनगिरो यो महेन्द्रादवेदीत् देवादेवाध्यगीष्ट स्मरहरनगरे शासनं जैमिनीयम् शेषाङ्कप्राप्तशेषामलभणितिरभूत् सर्वविद्याधरो यः पाषाणादपि पीयूषं स्यन्दते यस्य लीलया तं वन्दे पेरुभट्टाख्यं लक्ष्मीकान्तं महागुरुम् इति सः तत्र लिखति। एवञ्च अस्य पिता पेरुभट्टः ज्ञानेन्द्रभिक्षुः इति प्रसिद्धात् सन्यासिनः वेदान्तम् अधीतवान्। श्रीमद् ज्ञानेन्द्रभिक्षोः अधिगतसकलब्रह्मविद्याप्रपञ्चः। तदनन्तरं तर्कशास्त्रं, तर्कशास्त्रस्य द्वे शाखे अक्षपादप्रणीतसूत्राणां न्यायशास्त्रमिति प्रसिद्धिः। एवं कणादमुनिप्रणीतानां सूत्राणां वैशेषिकं शास्त्रमिति प्रसिद्धिः। एतद्द्वयमपि अधीतवान्। काणादीः आक्षपादीरपि गहनगिरो यो महेन्द्रादवेदीत्। महेन्द्र इति प्रसिद्धात् विदुषः अयं ज्ञातवान्। तदानीं मीमांसकेषु खण्डदेवः इति महान् मीमांसकः, तस्य ग्रन्थाः इदानीमपि विद्यार्थिभिः, मीमांसाशास्त्रविद्यार्थिभिः अधीयन्ते। तस्मात् खण्डदेवादेव पेरुभट्टः मीमांसाम् अधिजगे, मीमांसाम् अध्ययिष्ट। देवादेवाध्यगीष्ट स्मरहरनगरे, स्मरहरनगरम् इति वाराणसी, तत्र स्मरहरः शिवः, शिवस्य नगरं तत् इति। स्मरहरनगरे शासनं जैमिनीयम्। तदानीं शेषकृष्णः इति प्रसिद्धिः एकः वैयाकरणः। तस्मात् शेषाङ्कप्राप्तशेषामलभणितिः, शेषस्य अमलभणितिः इति। शेषः पतञ्जलिः, पतञ्जलिः सर्परूपः इति, आदिशेषस्य अवतारः इति प्रसिद्धिः। शेषाङ्कप्राप्तशेष अमलभणितिः अभूत् सर्वविद्याधरो यः तं पेरुभट्टं वन्दे। पेरुभट्टस्य वाग्वैखरी कीदृशी आसीदिति चेत् पाषाणादपि पीयूषं स्यन्दते यस्य लीलया। अश्मनः अपि पीयूषं,
पीयूषममृतं सुधा इत्यमरः सुधा एव प्रवहति तादृशविद्वत्वं पेरुभट्टस्य आसीत् तं वन्दे लक्ष्मीकान्तं लक्ष्म्याः लक्ष्मीः इति तस्य मातुः नाम लक्ष्मीकान्तं महागुरुम् इति रसगङ्गाधरस्य आदौ सः कथयति। एवञ्च एतादृशे विद्वद्वंशे अयं सञ्जातः जगन्नाथः इति ज्ञायते। अयं नानाशास्त्रेषु प्राप्तवैदुषीकः सर्वानपि प्राचीनान् ग्रन्थान् अधीत्य विशेषतः काव्यमीमांसायाम् अलङ्कारशास्त्रम् इति यद् ब्रूमः सा काव्यमीमांसा तस्यां काव्यमीमांसायाम् असदृशम् अतुल्यं पाण्डित्यं प्रापत्। तथा प्राप्य लोकाय श्रेष्ठं ग्रन्थं रसगङ्गाधरनामानम् अदात् इति वयं जानीमः। अस्य श्रीकृष्णविषये महती भक्तिः। करुणालहरी इति ग्रन्थः श्रीकृष्णस्य महिमानं वर्णयितुमेव तत्र प्रवृत्तः। तत्रत्य एव श्लोकविशेषः पद्यविशेषः भगिन्या प्रतिभया आदौ उदाहृतः। स्मृतापि तरुणातपं करुणया हरन्ति नृणाम्। अन्याः देवताः यदि तपसा प्रसन्नाः क्रियन्ते तदानीं तापम् अपहरन्ति, किन्तु कृष्णरूपा देवता स्मृतापि स्मृतिमात्रेण स्मरणमात्रेण सर्वं सन्तापं हरति। स्मृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युताम्। तत्र विद्युद्रूपेण गोप्यः कथ्यन्ते। कृष्णं परितः गोपिकाः नृत्यन्ति। ताः गोपिकाः विद्युतः इव सौदामिन्यः इव। अतः विद्युतां वलयैः सा देवता आवृता वर्तते। कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी। कलिन्दनाम्नः महर्षेः सञ्जाता नदी कालिन्दी। यमुनायाः अन्यत् नाम कालिन्दी इति। कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी। तत्र सुरद्रुमः कल्पद्रुमः वर्तते। तं कल्पद्रुमम् अवलम्ब्य श्रीकृष्णः तिष्ठति इति सुरद्रुमालम्बिनी। सा कादम्बिनी इति वदति। कादम्बिनी मेघमाला इत्यमरः। कादम्बिनी इति शब्दस्य मेघमाला इत्यर्थः। कृष्णः साक्षात् मेघमाला इव। तस्य वर्णः सर्वैः ज्ञायते खलु। अतः मेघमालारूपेण अत्र अध्यवसितः कृष्णः। कृष्णशब्दम् अनुक्त्वा अतिशयोक्त्यलङ्कारेण केवलम् उपमानं तत्र निर्दिश्य जगन्नाथः स्वस्य अलङ्कारचातुर्यम् अलङ्काररचनाप्रावीण्यं निदर्शयति। मदीयमतिचुम्बिनी भवतु सा कादम्बिनी मम या मतिः तहं चुम्बति इति मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी इति तत्र रसगङ्गाधरस्य आरम्भे वर्तते श्रीकृष्णस्य स्तुतिरूपेण। श्रीकृष्णस्य विषये अस्य जगन्नाथस्य कीदृशी भक्तिः
सः आत्मानं प्रति वदति मृद्वीकारसिता सिता समशिता स्फीतं निपीतं पयः स्वर्यातेन सुधाप्यधायी कतिधा रम्भाधरः खण्डितः तत्त्वं ब्रूहि मदीय जीव भवता भूयो भवे भ्राम्यता कृष्णेत्यक्षरयो अयं मधुरिमोद्गारः क्वचिल्लक्षितः। लोके विविधाः अनुभवाः। मृद्वीका, मृद्वीका इति शब्दस्य द्राक्षा इत्यर्थः। मृद्वीका गोस्तनी द्राक्षा इति अमरः। मृद्वीका रसिता, द्राक्षायाः रसः पूर्वमेव आस्वादितः। सिता समशिता, सिता शर्करा सापि भुक्ता, सिता समशिता। स्फीतं निपीतं पयः, यथा अद्य अत्र गृहे आगमनादूर्ध्वं क्षीरं पीतं मया, तथैव सः वदति जीवं प्रति स्फीतं निपीतं पयः। अस्मिन् लोके एव न, स्वर्गलोके, स्वर्गं गतेन सुधापि अधायि, अमृतमपि पीतं, सुधाप्यधायि कतिधा रम्भाधरः खण्डितः। तत्र ये पुण्यवन्तः सुकृतिनः स्वर्गलोकं गच्छन्ति तैः रम्भा प्राप्यते इति वदन्ति। तस्याः रम्भायाः अधरस्य मधुरिमा अपि त्वया ज्ञातः, एतत् सर्वमपि अनुभूतं। किन्तु सत्यं ब्रूहि, तत्त्वं ब्रूहि मदीय जीव भवता भूयो भवे भ्राम्यता। अस्मिन् संसारे पुनः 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 मुहुर्मुहुः भ्रमणं कुर्वता भवता कृष्ण इत्यक्षरयोः यः मधुरिमोद्गारः वर्तते सः अन्यत्र लक्षितः किं? द्राक्षायां वा सुधायां वा रम्भाधरे वा एतादृशः मधुरिमा अस्ति किम् इति पृच्छति। सर्वातिशायी मधुरिमा कृष्णनाम्नि वर्तते, अन्यत्र क्वापि नास्ति इति तस्य अनुभवः। एतादृशी भक्तिः जगन्नाथस्य श्रीकृष्णे। अतः श्रीकृष्णविषये तदनन्तरं तस्य गङ्गायां परमा भक्तिः। गङ्गायाः विषये यदा जगन्नाथः कवितां कर्तुम् आरभते तदा तस्य प्रतिभा जाज्वलीति। समृद्धं सौभाग्यं सकलवसुधाया किमपि तत् महैश्वर्यं लीलाजनितजगतः खण्डपरशोः श्रुतीनां सर्वस्वं सुकृतमतमूर्तं सुमनसां सुधा सोदर्यन्ते सलिलम् अशिवं न शमयतु इति आरभते। तत्र रूपकं विविधरूपेण रूपकालङ्कारः तत्र उपयुज्यते। समृद्धं सौभाग्यं सकलवसुधाया किमपि तत् महेश्वर्यं लीलाजनितजगतः खण्डपरशोः। खण्डपरशोः शिवः, शिवस्य महेश्वर्यम् एव गङ्गारूपेण अत्र प्रवहति। खण्डपरशो श्रुतीनां सर्वस्वं, वेदानां सर्वस्वं क्व वर्तते इति चेत् इमं मे गङ्गे यमुने इति वेदश्रुतिः यद्वदति तस्याः श्रुतीनां सर्वस्वं सुकृतमथ मूर्तं सुमनसां। सुमनसः इत्यस्य त्रयः अर्थाः भवन्ति। स्त्रियः सुमनसः पुष्पम् इति, पुष्पम् इत्यर्थे सुमनशब्दः वर्तते। एवं शोभनं मनः येषां ते सुमनसः विद्वांसः, देवतानामपि सुमनसः इति नाम वर्तते। तस्मात् देवतानां वा
पुष्पाणां वा विदुषां वा सुकृतं सुकृतमथ मूर्तं मूर्तरूपेण आगतं सुकृतमिति सुकृतमथ मूर्तं सुमनतां सुधा सौदर्यन्ते अनेकेषु पुस्तकेषु सुधा सौन्दर्यन्ते इति अपपाठः दृश्यते मुद्रितपुस्तकेषु वस्तुतः सुधा सोदर्यन्ते इति समानोदर्य सोदर्य सगर्भ्य सहजाः समाः इत्यमरः सोदरार्थे सोदर्य शब्दः वर्तते सुधा सोदर्यम् अमृतस्य सहोदरमेव सुधा सोदर्यन्ते सलिलम् अशिवं न शमयतु इति गङ्गालहरी इति ग्रन्थः वर्तते तत्र 50 पद्यानि दृश्यन्ते एकं वा द्वे वा अधिकतया दृश्येते शिखरिणी छन्दसः प्रयोगे स्वारस्यं तत्र द्रष्टव्यं लहर्यां पूर्वम् आचार्यैः शङ्करैः सौन्दर्यलहरी इति ग्रन्थः शिखरिणी छन्दसि विरचितः एवं लहर्यः बह्व्यः शिखरिणी छन्दसि दृश्यन्ते तत्र गङ्गालहरी अपि तथैव वर्तते गङ्गालहरी इति ग्रन्थः अयमेव ग्रन्थः कन्नडकवेः बेन्द्रेवर्यस्य इळिदुबाताय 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 इळिदुबा इत्यादि गङ्गास्तवस्य रचनायां स्फूर्तिम् अदादिति स्वयं बेन्द्रे कविः वदति जगन्नाथस्य गङ्गालहरीं दृष्ट्वा स्फूर्तिं प्राप्य इयं कविता मया व्यरचि इति वदति तत्र अतीव सुन्दराणि पद्यानि पाण्डित्यस्य निकषः तत्र द्रष्टव्यः समुत्पत्तिः पद्मा रमण पद पद्मामलनखात् निवासः कंदर्प प्रतिभट जटाजूट भवने अथायं व्यासंगो हतपतित निस्तारण विधौ न कस्मादुत्कर्षः तव जननी जायेत जगति हे जननी तव उत्कर्षः कस्मात् कारणात् न जायेत सर्वाणि कारणानि वर्तन्ते उत्कर्षे प्रथमतः यस्य कस्यापि श्रेष्ठत्वं निरूपयितुं तस्य उत्पत्तिः क्वा इति पृच्छन्ति गङ्गायाः उत्पत्तिः क्वाभूत् समुत्पत्तिः पद्मारमण पद पद्मामलनखात् पद्मारमणः विष्णुः लक्ष्मी पद्मालया पद्मा इत्यमरः पद्मा शब्दस्य लक्ष्मीः इत्यर्थः पद्मारमणस्य पदपद्म अमलनखात् गङ्गायाः उत्पत्तिः समुत्पत्तिः पद्मारमण पदपद्मामलनखात् क्व वसति अयं मनुष्यः इति पृच्छामः तथैव गङ्गा क्व वसति निवासः कंदर्प प्रतिभट जटाजूट भवने कंदर्पः मन्मथः कंदर्पस्य प्रतिभटः शत्रुः शिवः तस्य जटाजूटमेव भवनं मन्दिरं तत्र वसति गङ्गा तत्र खलु वसति निवासः कंदर्प प्रतिभट जटाजूट भवने किं कार्यं करोति अयं मनुष्यः इति पृच्छामः तस्य योग्यतां निर्धारयितुं गङ्गा किं कार्यं करोति अथायं व्यासंगो हतपतितनिस्तारणविधौ लोके ये हताः लोके ये पतिताः लोके ये पापिनः तेषाम् उद्धारः एव गङ्गायाः मुख्यं कर्म एतादृशकर्मणि तव व्यासंगः सतताभ्यासः अथायं व्यासंगो हतपतितनिस्तारणविधौ
न कस्मादुत्कर्षः किं कारणं नास्ति यानि यानि कारणानि तानि सर्वाणि गंगे त्वयि वर्तन्ते इति तत्र वर्णनं निधानं धर्माणां किमपि च विधानं नवमुदां प्रधानं तीर्थानां विमलपरिधानं त्रिजगतः समाधानं बुद्धेः अथ खलु तिरोधानमधियां श्रियाम् आधानं नः परिहरतु तापं तव वपुः धाधातोः कीदृशेषु कीदृशेषु अर्थः सम्भवति संस्कृतभाषायाः पाण्डित्यं यदि परीक्षणीयम् एतादृशस्थलेषु परीक्षणीयं प्रथमतः निधानं निधि निधानं धर्माणां किमपि च विधानं नवमुधां मुत् इति शब्दस्य आनन्दः इत्यर्थः प्रीतिः इत्यर्थः मुत् प्रीतिः प्रमदो हर्षः इत्यमरः नवमुदां नवीनानां मुदां विधानं विधत्ते द्विधायि धारणपोषणयोः तस्य प्रयोगः तत्र किमपि च विधानं नवमुदां प्रधानं तीर्थानां सर्वेषां तीर्थानां लोके विद्यमानानां सर्वासां नदीनां प्रधानं तीर्थानां विमलपरिधानं त्रिजगतः जगत्त्रयस्यापि विमलं परिधानं वस्त्रम् इत्यर्थः परिधत्ते इत्यस्य धारयति इत्यर्थः विमलपरिधानं त्रिजगतः समाधानं बुद्धेः अथ खलु तिरोधानम् अधियां दुर्बुद्धीनां तिरोधानं श्रियाम् आधानम् आदधाति दृढ़तया तत्र क्षिपति इत्यर्थः श्रियाम् आधानं न परिहरतु तापं तव वपुः एवं एतादृशैः पद्यैः हृद्यैः अयं जगन्नाथः गंगां स्तवीति एतादृशीं स्तुतिं कृत्वा तां गंगामेव एवं वदति बधानद्रागेव दृढिमरमणीयं परिकरम् बधानद्रागेव दृढिमरमणीयं परिकरम् न कुर्यास्त्वं हेलाम् इतरजनसाधारणधिया जगन्नाथस्यायं सुरधुनि समुद्धारसमयः हे सुरधुनि हे सुर नदी धुनि इत्यस्य नदी इत्यर्थः हे सुरधुनि बधानद्रागेव दृढिमरमणीयं परिकरं किरीटे बालेन्दुं नियमय पुनः पन्नगगणैः हे गंगे द्रागेव शीघ्रमेव द्राग झटित्यञ्जसाह्नाय इत्यमरः द्रागेव दृढिमरमणीयं परिकरं बधाना बन्धं कुरु इति बध्नाति इत्यस्य लोटि मध्यमपुरुषे एकवचने रूपं बधान द्रागेव दृढिमरमणीयं परिकरं किरीटे बालेन्दुं नियमय पुनः पन्नगगणैः वयं किरीटं रज्ज्वा बध्नीमः गंगा शिरसि बालेन्दुं किरीटं पन्नगैः बध्नाति किरीटे बालेन्दुं नियमय पुनः पन्नगगणैः सर्पगणैः न कुर्यास्त्वं हेलाम् इदं किं कथञ्चित् कुर्मः इमम् उद्धरामः इति अवज्ञां मा कार्षीः न कुर्यां त्वं हेलाम् इतरजनसाधारणधिया अन्ये जनाः यथा वर्तन्ते माम् आश्रितवन्तः तादृशः एव अयमपि इममपि उद्धरामि इति अन्यथा चिन्तां मा कार्षीः
किमर्थं जगन्नाथस्यायं सुरधुनी समुद्धार समय अहं जगन्नाथः एकस्मिन् अर्थे समस्तस्य जगतः नाथः अन्यस्मिन् अर्थे अहम् अनेकानि पापानि अकार्षम् तादृशं पापिनं समुद्धर्तुं गङ्गयापि अधिकः प्रयत्नः कर्तव्यः भवति अतः न कुर्यास्त्वं हेलाम् इतरजनसाधारणधिया जगन्नाथस्यायं सुरधुनी समुद्धार समयः इति गङ्गां प्रत्येव वदति एतादृशः भक्तः श्रेष्ठस्य भक्तस्य देवेपि तादृशस्वातन्त्र्यं वर्तते अतः एवं वदति एवं लक्ष्मीलहरीम् अयं रचितवान् यमुना विषये सुधालहरी एवं किंचित गद्यकाव्यमपि रचितमिति प्रतिभाति रसगंगाधरे यमुना गद्यस्य द्वे वाक्ये उदाहृते वर्तेते सः ग्रन्थस्तु नोपलब्धः किन्तु रसगंगाधरे द्वे वाक्ये तत्र उदाहृते विद्येते तत्र तनयमैनाक गवेषण लंबीकृत जलधिजठर प्रविष्ट हस्तायमानायाः इति तत्र तादृश गद्यं सः रचयति सर्वत्र अयं प्रभुः जगन्नाथः संस्कृतभाषायाः प्रयोगे लालित्यं पाण्डित्यं सर्वमपि अस्मिन् दृश्यते ततः अनेन रचितानां सुभाषितानां संग्रहः वर्तते भामिनीविलासः इति भामिनीविलासाख्यः ग्रन्थः अनेन तत्र सुभाषितानां संग्रहः वर्तते विद्वांसो वसुधातले परवचश्लाघासु वाचय्यमाः इति वदति विद्वांसः सूर्योदयं वर्णया इति ब्रूमः चेत् विशालग्रन्थेन कुर्वन्ति भूमिं वर्णया धनस्य महिमानं वर्णयन्ति किन्तु अन्यस्य पण्डितस्य विषये किञ्चित् ब्रूहि इति चेत् वाचयमाः भवन्ति मूकाः इव जायन्ते विद्वांसो वसुधातले परवचश्लाघासु वाचय्यमाः एवं सति यद्यपि मम एतादृशं पाण्डित्यं वर्तते अहम् एतावत् कृतवान् किन्तु अन्ये न वदन्ति आस्ये धास्यति कस्य लास्य पदवीं धन्यस्य कामातुरस्वर्वामाधर माधुरीमदरयन् वाचां विलासो मम आबाल्यात् महताश्रमेण गुरुसेवया ग्रन्थ अध्ययनेन एतादृशं पाण्डित्यं लब्धं किन्तु मदीयं वचः इदं सुन्दरम् इति कस्य मनसि लास्यं करोति आस्ये धास्यति कस्य लास्य पदवीं धन्यस्य कामातुरस्वर्वामाधर माधुरीम् अधरयन् वाचां विलासो मम इति पृच्छति एतादृशी शक्तिः तस्य इदमेव आश्चर्यम् अस्माकं यथा तथा जगन्नाथस्यापि मातृभाषा तेलुगुभाषा प्रायशः आसीत् व्यवहारभाषा तदानीन्तनी पर्शियन् भाषा इति मोगल् चक्रवर्तीनाम् आस्थानेषु प्रयुज्यमाना भाषा इति आसीत् तथापि देववाण्यां संस्कृतभाषायाम् एतादृशं पाण्डित्यं कियता तपसा कियता अध्ययनेन तेन अर्जितम् एतत् आश्चर्यं करोति तादृशं प्रभुत्वं तस्य भाषायां तथा तत्र वदति एवं व्याकरणे अव्याकरणमधीतं
ಭಿನ್ನದ್ರೋಣ್ಯ ತರಂಗಿಣೀ ತರಣಂ ಭೇಷಜಂ ಅಪಥ್ಯ ಸಹಿತಂ ತ್ರಯಮಿದಂ ಅಕೃತಂ ವರಂ ನ ಕೃತಂ. ವ್ಯಾಕರಣಾಧ್ಯಯನಂ ವಿನಾ ಯತ್ ಅನ್ಯದಧ್ಯಯನಂ ಕ್ರಿಯತೆ ತತ್ ಅಕೃತಮೇವ ವರಂ ಕೃತಂ ನ ವರಂ. ಅವ್ಯಾಕರಣಮಧೀತಂ ಭಿನ್ನದ್ರೋಣ್ಯ ತರಂಗಿಣೀ ತರಣಂ ಯದಿ ಭವಂತಃ ನ ಕರಿಷ್ಯಂತಿ ತದಾನಿಮೇವ ಭವತಾಂ ಕ್ಷೇಮಂ. ತತ್ ಕೃತ್ವಾ ಅನ್ಯೇನ ಕೇನಾಪಿ ದೇಹಸ್ಯ ವಾ ಶವಸ್ಯ ವಾ ನಿಷ್ಕಾಸನಂ ಕ್ರಿಯೇತ. ಭೇಷಜಂ ಅಪಥ್ಯ ಸಹಿತಂ. ವೈದ್ಯಃ ಔಷಧಂ ದದಾತಿ, ಔಷಧಂ ಸ್ವೀಕರೋತಿ, किन्तु वैद्येन यत् पथ्यं कथितं तत् न अनुसरति. भेषजम् अपथ्यसहितं त्रयमिदम् अकृतं वरं न कृतम् इति वदन्ति. अनेन जगन्नाथेन व्याकरणम् अतीव सम्यक् अधीतम्. भट्टोजिदीक्षितः सिद्धान्तकौमुदीं विरच्य तद्व्याख्यानं प्रौढमनोरमा इति शब्देन रचितवान्. तादृशीं प्रौढमनोरमां खण्डयितुं जगन्नाथः प्रौढमनोरमा कुचमर्दिनी इति व्याख्यां रचयामास. व्याकरणेपि तस्य तादृशं पाण्डित्यम् आसीत् ज्ञायते. एवं वेदान्ते नानाशास्त्रेषु तस्य पाण्डित्यं प्रसिद्धं वर्तते. किन्तु मुख्यतया सः कविः. काव्यमीमांसायां तस्य मुख्यः आसक्तिविशेषः जागर्ति. अत एव तस्य परममुख्यो ग्रन्थः रसगङ्गाधरः इति लभ्यते. दुर्दैवात् अस्माकं दुर्दैवात् अयं ग्रन्थः अपूर्णः उपलभ्यते, पूर्णतया नोपलभ्यते. रसगङ्गाधर, गङ्गाधरशब्दः तत्र वर्तते. गङ्गाधरः इत्यस्य शिवः इत्यर्थः. शिवः पञ्चाननः इति प्रसिद्धिः, पञ्चमुखानि शिवस्य इति. अतः कारणात् अस्यापि पञ्चभागाः भवेयुः इति तस्य मनसि आशा आसीत् इति चिन्तयामः. किन्तु द्वितीयाननस्य मध्ये एव विच्छिद्यते ग्रन्थः. प्रथमाननं पूर्णं लभ्यते, द्वितीयानने अलङ्काराः, तत्र उत्तरालङ्कारस्य कश्चन श्लोकः अर्धे परित्यक्तः. सः श्लोकः अपि पूर्णः नास्ति, मध्ये परित्यक्तः वर्तते. अन्येषु भागेषु सः किं किं लीलाखीषति स्म, लिखितुम् इच्छति स्म इति वयं न जानीमः. तादृशः ग्रन्थः रसगङ्गाधरः वर्तते. तत्र कालिदास इव जगन्नाथः विनयं न प्रदर्शयति. कालिदासस्य ग्रन्थेषु तादृशः महाकविः, तथापि सः विनयं दर्शयति. प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः इति आत्मानम् अपहास्यास्पदं दर्शयति. अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूदिभिः मणौ वज्रसमुत्कीर्णे सूत्रस्येवास्ति मे गतिः इति मम अल्पीयसी शक्तिः इत्येव वदति. कालिदासः सर्वत्रापि सर्वेषु ग्रन्थेषु तथा वदति. किन्तु अयं जगन्नाथः तथा न. तस्य आत्मनि महान् अभिमानः. मादृशस्य कवेः कृतिं को वा अतिशयितुं शक्नोति, न कश्चित् एवं कर्तुम् अर्हति इति तस्य अभिप्रायः. सः वदति, अन्ये तु मम्मटादयः, आनन्दवर्धनादयः, अप्पय्यदीक्षितादयः अन्येषां कवीनां श्लोकान् स्वीकृत्य
लक्ष्यत्वेन ग्रन्थान् निर्ममिरे, किन्तु अहं तथा न करोमि। स्वयं सर्वेषाम् अलङ्काराणां सर्वेषां रसानाम् उदाहरणानि अहमेव करोमि। मन्निर्मितान्येव पद्यानि मम ग्रन्थे वर्तन्ते। निर्माय नूतनमुदाहरणानुरूपं काव्यं मयात्र निहितं न परस्य किञ्चित्। किं सेव्यते सुमनसां मनसापि गन्धा कस्तूरिका जननशक्तिभृता मृगेण इति वदति। नूतनम् उदाहरणानुरूपं काव्यं निर्माय मया अत्र निहितं, रसगङ्गाधरे निहितं, सर्वं मया अत्र निहितं, न परस्य किञ्चित्। कालिदासस्य वा श्रीहर्षस्य वा अन्यस्य कस्यापि वा श्लोकं न गृह्णामि। अस्य परिपूर्णम् उदाहरणं यदि अपेक्षते मम श्लोकमेव गृह्णन्तु। तत्र वैदर्भी इति काचन रचना, विदर्भदेशे जाता रचना, संस्कृतभाषायाम् अतीव श्रेष्ठा रचना वैदर्भी इति कथ्यते, वैदर्भी शैली इति। वैदर्भीं शैलीं सः लक्षयति। माधुर्य भार भंगुर सुंदर पदवर्ण विन्यासा व्युत्पत्ति मुद्गिरन्ति निर्मातुर्या प्रसादयुता तां विबुधा वैदर्भीं वदन्ति वृत्तिं गृहीत परिपाकाम् इति वैदर्भीं लक्षयति। उत्तरत्र किं वाक्यम्? अस्याः रीतेः उदाहरणानि मदीयानि सर्वाण्येव पद्यानि। कालिदासस्य वैदर्भी शैली इति लोके प्रसिद्धिः। या वैदर्भगिरां वासः कालिदासादनन्तरं सरस्वतीव कार्नाटी विजयांका जयत्यसौ इति कन्नड देशस्य एका कवयित्री, एका महिला कविः विजयांका इति बिज्जिका इति सा कथ्यते। सरस्वतीव कार्नाटी विजयांका जयत्यसौ या वैदर्भगिरां वासः कालिदासादनन्तरम् इति प्राचीनाः कथयन्ति। किन्तु अयं वैदर्भ्याः उदाहरणानि मदीयानि सर्वाण्येव पद्यानि इति घोषयति। एतादृशः अभिमानः जगन्नाथस्य। तत्र रसगङ्गाधर नाम सन्दर्भोऽयं चिरं जयतु किंच कुलानि कवीनां निसर्गसम्यञ्चि रञ्जयतु। तत्र पूर्वार्धे रसगङ्गाधर नाम सन्दर्भोऽयं चिरं जयतु किंच कुलानि कवीनां निसर्गसम्यञ्चि रञ्जयतु। शब्दस्य चमत्कारः कीदृशः? यदि सरस्वती वशे वर्तते तदानीं तादृशानि वचांसि मुखात् स्वयम् उद्गिरन्ति, अन्यथा न लभ्यन्ते। अस्मादृशानां तु एतादृशानि ज्ञातुं शक्तिः जाता खलु गुरूणाम् अनुग्रहात्, तत्रैव सन्तुष्टिः। एवं रचनां करोति सः। तत्र रसगङ्गाधरे परिष्कुर्वन्तु अन्ये सहृदयधुरीणाः कतिपय अन्ये ग्रन्थान् रचयन्तु नाम किं तेन मम तत्र यः प्रयासः सः व्यर्थः न भवति। तिमीन्द्राः संक्षोभं विदधतु पयोदे पुनरिमे किमेतेन आयासो भवति विफलो मन्दरगिरेः। समुद्रः वर्तते, समुद्रे तिमीन्द्राः, तिमिशब्दस्य मीनः इत्यर्थः।
तिमिङ्गिलः तिमीन् गिलति इति तिमिङ्गिलः तिमीन्द्राः वर्तन्ते ते तत्र उत्प्लुत्य गच्छन्ति तदानीं समुद्रस्य कश्चन क्षोभः जायते तिमीन्द्राः संक्षोभं विदधतु पयोधेः पुनरिमे किन्तु तादृशेन संक्षोभेण मन्दरगिरेः यः प्रयासः सः व्यर्थः न भवति तथा अन्ये मम्मटादयः अलङ्कारग्रन्थान् रचयन्तु नाम मम प्रयासः एतावता विफलः न भवति तथा च अहं मन्दरपर्वतसमानः अन्ये तावत् केवलं मीनवत् इतस्ततः चलन्ति इति सूचयति एतादृशः अभिमानः जगन्नाथस्य तादृशं प्रभुत्वं प्राप्य रसगङ्गाधरं रचितवान् तत्र मुख्यतया रसगङ्गाधर इति नाम्न्येव अस्मिन् ग्रन्थे रसस्य प्राधान्यमिति सूचयति रसवद्वाक्यं काव्यं भाषा या भवति सा भवतु कन्नडभाषा भवतु तेलुगुभाषा भवतु पर्वत समीपे ये वसन्ति येषां भाषायाः लिपिरपि नास्ति सापि भाषा भवतु नाम किन्तु यदि तद्वाक्यं रसवद्भवति तत् काव्यमित्येव परिगणनीयं रसवद्वाक्यं काव्यं नीरसस्तु प्रबन्धो यः सोपशब्दो महान् कवेः इति आनन्दवर्धनः वदति कवेः महान् अपशब्दः अपकीर्तिजनकः शब्दः कः इति चेत् अस्य प्रबन्धः नीरसः इति जनाः वदन्ति चेत् स एव अपशब्दः अतः रसस्य प्राधान्यं काव्ये इति सूचयितुं रसगङ्गाधरः इति नामकृतम् अतः रसानाम् अत्र प्रामुख्यं वर्तते को नाम रसः रसस्य उत्पत्तिः कथं रसे के दोषाः सम्भवन्ति कवेः मनसि या रसानुभूतिः जाता सा सहृदयस्य हृदये पुनः कथम् उत्पद्यते एतेषां प्रश्नानाम् उत्तरं दातुं भरतः नाट्यशास्त्रे षष्ठाध्याये प्रथमतः प्रयत्नं करोति तत्र एकं वाक्यं वर्तते विभावानुभावव्यभिचारे संयोगात् रसनिष्पत्तिः एतस्य एकस्य वाक्यस्य विवरणमेव सर्वमपि अलङ्कारशास्त्रम् एतद् अलङ्कारशास्त्रमिति ये ग्रन्थाः वर्तन्ते तेषां सर्वेषामपि सूत्रं रससूत्रं तदेव विभावानुभावव्यभिचारे संयोगात् रसनिष्पत्तिः इति अस्य एकस्य वाक्यस्य अर्थः कः तात्पर्यं किम् इति वर्णयितुं बहवः व्याख्याकाराः श्रमम् अकार्षुः तत्र सुदैवात् अभिनवगुप्ताख्यः काश्मीरकः श्रेष्ठः विद्वान् अभिनवभारतीं नाम व्याख्यां नाट्यशास्त्रस्य जग्रन्थ तादृशग्रन्थे अभिनवभारत्याम् अस्य सूत्रस्य वर्णना विस्तरशः दत्ता तत्र अभिनवगुप्तः कथयति पूर्वं लोल्लटो नाम विद्वान् अस्य सूत्रस्य व्याख्यानं चकार तस्य अभिप्रायः कः
सः अभिप्रायः न समीचीनः इति श्रीशङ्कुको नाम अन्यः विद्वान् दोषान् परिहृत्य स्वाभिप्रायान् कथं प्रकटीचकार तदपि तत्र लिखितम्। एतदुपरि आनन्दवार्धनोत्तरकालोद्भवः भट्टनायकः हृदयदर्पणाख्ये ग्रन्थे स्वाभिप्रायं प्रकटितवान्। एते विचाराः वस्तुतः एकैकस्य मतस्य विषये एकस्मिन् दिवसे उपन्यासः कर्तव्यः। एतादृशाः विचाराः, लोल्लटस्य मतं किं, श्रीशङ्कुकस्य मतं किं, भट्टनायकस्य मतं किम्, एतदुपरि अभिनवगुप्तः स्वाभिप्रायं वदति, किन्तु तत्र प्राचीनानां मतानि न दूषितानि, तानि आश्रित्य नूतनः विचारः प्रतिपाद्यते। ऊर्ध्वोर्ध्वमारुह्य यदर्थतत्त्वं धीः पश्यति श्रान्तिमवेदयन्ति फलं तदाद्यैः परिकल्पितानां विवेकसोपानपरम्पराणाम्। एवं वदति अभिनवगुप्तः। इदानीं षड्वर्षवयाः बालिकापि गणकयन्त्रं पुरस्तात् निक्षिप्य अद्भुतानि दर्शयति, सर्वमपि करोति। तत्र किं कारणं? प्राचीनाः विज्ञानिनः तपः कृत्वा तत्सर्वं शोधितवन्तः। तदाश्रयेण वयमपि सर्वं कुर्मः। अत्र एतादृशं यन्त्रं निक्षिप्य बेङ्गळूरुनगरे या वर्तते, कोलार्नगरे यः वर्तते, तैः सर्वैः साकं सम्पर्कः अस्माभिः प्राप्यते। किं कारणं? विज्ञानिभिः तावान् श्रमः कृतः। इदानीं तु अस्माकं बुद्धिः सुलभमेव ऊर्ध्वम् आरुह्य सकलं सत्यं पश्यति। तत्र तेषां तपः कारणं, न अस्माकं श्रमः। ऊर्ध्वोर्ध्वमारुह्य यदर्थतत्त्वं धीः पश्यति श्रान्तिमवेदयन्ति फलं तद् आद्यैः परिकल्पितानां विवेकसोपानपरम्पराणाम्। चित्रं निरालम्बनमेव मन्ये प्रमेयसिद्धौ प्रथमावतारं तन्मार्गलाभे सति सेतुबन्धपुरप्रतिष्ठादिन विस्मयाय कस्मिन्नपि विषये नूतनः विषयः येन आविष्क्रियते स एव वन्द्यः। इदानीम् अस्माकं देशेपि चलदूरवाणीं निर्मान्ति। कथं? तैः कृतं तदनुकृत्य वयमपि कुर्मः इति। किन्तु प्रथमं यः तद् आविष्चकार सः वन्दनीयः। किमर्थं? निरालम्बने पथि सः आविष्कारं कृतवान्। चित्रं निरालम्बनमेव मन्ये प्रमेयसिद्धौ प्रथमावतारं तन्मार्गलाभे सति सेतुबन्धपुरप्रतिष्ठादि न विस्मयाय। तस्मात् सतामत्र न दूषितानि मतानि तान्येव तु शोधितानि। अभिनवगुप्तस्य कीदृशः विनयः तत् दृश्यते। तस्मात् सतामत्र न दूषितानि मतानि तान्येव तु शोधितानि इति सः वदति। तादृशं सर्वमपि ज्ञात्वा अयं जगन्नाथः रसगङ्गाधरे सर्वाणि मतानि उपन्यस्यति। प्राचीनानि सर्वाणि मतानि उपन्यस्य तत्र उपनिषदाम् आधारेण
रसो वै सः रसगृह्येवायं लब्ध्वा आनंदी भवति इति तैत्तिरीयोपनिषद्वाक्यं। तादृशवाक्य आधारेण आत्मनः यत् निजं स्वरूपं तत्स्वरूपमेव रसः, सः आत्मा एव रसः, रसो वै सः। अत एव कारणात् अस्माकम् एतादृशसन्दर्भेषु आनन्दस्य आविर्भावः स्वतः स्वरूपमेव आनन्दरूपम्। आनन्दो ब्रह्मेति व्यजानात्, तस्मात् तादृश ब्रह्मानन्दसहोदरः अयं काव्यानन्दः, काव्ये वा नाटके वा यस्यां कस्याञ्चित् कलायां वा तादृश अनुभवेन जायमानः अयम् आनन्दः विशिष्टः इति तादृशस्य रसस्य स्वरूपम् अयं जगन्नाथः नव्यास्तु इति इदानीन्तनास्तु तत्र आत्मानम् अभिप्रैति तादृश अभिप्रायेण विवृणोति। भट्टनायकस्य विशेषः अयं यत् सः साधारणीकरणं नाम परिकल्पनां प्रस्तुतवान्। जनरलैजेशन्, यूनिवर्सलैजेशन् इति आङ्ग्लभाषायां कथयन्ति। तादृशी भावना यदि नोत्पद्यते, काव्यं पठित्वापि नाटकं दृष्ट्वापि रसानुभवः न जायते। तत्र ये उपविष्टाः प्रेक्षकाः सर्वेपि रसानुभवं कुर्वन्ति इति न भ्रान्तिः कर्तव्या। स्तम्भकुड्यादिवत् केचन उपविशन्ति, अर्थमज्ञात्वापि हसन्ति। सर्वविधाः प्रेक्षकाः भवन्ति। प्रेक्षकस्य कीदृशी योग्यता इत्यपि भरतः नाट्यशास्त्रे वदति। सर्वे प्रेक्षकाः रसानुभवं कुर्वन्ति इति न। अतः एतादृशसन्दर्भे तादृशं साधारणीकरणं प्राप्तव्यं। तत्र कस्य योग्यता अस्ति। इदानीम् अयं दुष्यन्तः, इयं शकुन्तला इत्यादि ज्ञानमेव यस्य वर्तते तेन पूर्णः रसानुभवः न क्रियते। तत्र आत्मनः तत्रत्यस्य नायकस्य च तादात्म्यं यस्मिन् उपजायते सः तादृशं रसानुभवं प्राप्नोति इत्यादि रसगंगाधरे विस्तरेण प्रतिपादितम्। तादृशः बुद्धिमान् अयं जगन्नाथः शाहजहानस्य एकः पुत्रः आसीत्, दाराशिको इति प्रथमः पुत्रः। स एव उत्तरत्र चक्रवर्ती भविष्यति इति सर्वेषां निरीक्षा आसीत्। शाहजहानस्यापि स एव आशयः आसीत्। सः दाराशिकोः उपनिषदाम् अध्ययनमपि कृतवान्। किन्तु दुर्दैवात् औरङ्गजेबः स्वभ्रातॄन् त्रीनपि मारयित्वा स्वयं सिंहासनम् आरुरोह। एतदेव दौर्भाग्यम् अस्माकं देशस्य। तावत्पर्यन्तं यदा दाराशिकोः आसीत्, यदा शाहजहानस्य प्रभुत्वम् आसीत्, तदानीं जगन्नाथः अतीव वैभवेन सुखेन कालं नयति स्म। दिल्लीवल्लभ पाणिपल्लवतले नीतं नवीनं वयः। नवीनं वयः, यौवनं मया दिल्लीवल्लभस्य शाहजहानस्य पाणिपल्लवतले नीतम् इति वदति।
ದಿಲ್ಲೀವಲ್ಲಭ ಪಾಣಿ ಪಲ್ಲವತಲೆ ನೀತಂ ನವೀನಂ ವಯ ಕಿಂತು ತದನಂತರಂ ತಸ್ಯ ನಿರಾಶ್ರಯತ್ವಂ ಜಾತಂ ಸಹ ಕಾಮರೂಪದೇಶಂ ಅಸ್ಸಾಂ ಇತಿ ಕಥ್ಯತೆ ಖಲು ತತ್ರ ಗತಃ ರಾಜಸ್ಥಾನಂ ಗತಃ ಜಗತ್ಸಿಂಹः इति तदानीं कश्चन राजा आसीत् राजस्थानप्रदेशे तन्नाम्नि जगदाभरणम् इति ग्रन्थमपि अनेन रचितं जगन्नाथेन तत्र गतः किन्तु अन्ये कथम् एतादृशं कविं पोषयितुं शक्नुवन्ति यदि कश्चन अजः अविर्वा यः कश्चित् पोषयितुं शक्नोति किन्तु गजं कः पोषयितुं शक्नोति अस्माकं गृहे पोषयितुं शक्नुमः वा एवं जगन्नाथः पोषणीयः इति चेत् केन नृपेण शक्यते दिल्लीश्वरो वा जगदीश्वरो वा मनोरथान् पूरयितुं समर्थः अन्येन केनापि नृपेण दत्तं शाकाय वा स्यात् लवणाय वा स्यात् तावदेव एवं तस्य दुःखं सञ्जातं तस्मात् सः रसगङ्गाधरस्य एकस्मिन् श्लोके वदति एकस्मिन् पद्ये वदति पुरा सरसि मानसे सरससारसालिस्खलत्परागसुरभीकृते पयसि यस्य नीतं वयः स पल्वलजलेधुना मिलदनेकभेकाकुले मरालकुलनायकः कथय रे कथं वर्ततां मरालकुलनायकः मरालः हंसः मरालकुलनायकः पूर्वं सुखमुवास पुरा सरसि मानसे मानस सरोवरे पुरा सरसि मानसे सरस सारसालिस्खलत् पराग सुरभीकृते पयसि येन नीतं वयः सः इदानीं पल्वलजले पल्वल आङ्ग्लभाषायां पडल् इति कथयन्ति पल्वलजलेधुना मिलदनेकभेकाकुले तत्र के वर्तन्ते मुण्डूकाः मिलदनेकभेकाकुले मरालकुलनायकः कथय रे कथं वर्तताम् इति आत्मनः स्थितिं तत्र हंसे आरोप्य कथयति एतादृशी स्थितिः भवति सर्वेषामपि किं कुर्मः जीवनस्य अवस्था सर्वदा समाना न भवति तथा कष्टमपि अयं दृष्टवान् यदा तु शाहजहानस्य आश्रयः आसीत् तदानीं तस्य प्रीतिः तस्य प्रेम कस्याञ्चित् यवनकन्यायाम् अजायत इति वदन्ति तां बहुधा वर्णयति अयं केषुचित् श्लोकेषु इति कथयन्ति ते श्लोकाः तानि पद्यानि जगन्नाथस्य एव वा अन्यस्य वा अहं न जानामि किन्तु अतीव सुन्दराणि पद्यानि तत्र संशयः नास्ति इयं सुस्तनी मस्तकन्यस्तकुम्भा कुसुम्भारुणं चारुचेलं वसाना समस्तस्य लोकस्य चेतः प्रवृत्तिं गृहीत्वा घटेन्यस्य यातीव भाति इत्यादि तां वर्णयति तस्याः प्रेम अस्मिन् आसीत् एवं सुखेन कालं नीतवन्तौ इति जनाः कथयन्ति अनेन कारणेन जगन्नाथस्य विषये सम्प्रदायस्थानां विप्राणां कोपः सञ्जातः इत्यपि कथा वर्तते तत्र ऐतिहासिकं सत्यं वा न वा वयं न जानीमः अपि तु तथा प्रतीतिः वर्तते
गङ्गातटे अतीव सन्तोषेण सह आसीत्। गङ्गायाः प्रवाहे एव तस्य देहः गतः इत्यपि कथयन्ति। सत्यं वा न वा न जानीमहे, किन्तु तस्य रसगङ्गाधरः अपूर्ण एव इदानीम् उपलभ्यते इति पश्यामः। एतादृशः पण्डितराजः यथार्थनाम, तत्र संशयः नास्ति। केवलं अभिमानेन येन केनापि प्रशस्तिः दत्ता इति न चिन्तनीयम्। तेन अप्पय्यदीक्षितस्य चित्रमीमांसायाः विषयाणां खण्डन रसगङ्गाधरे अलङ्कारे उपलभ्यते। प्रायः तयोः परस्परदर्शनं न अभवदिति चिन्तयामि, कालः दृश्यते चेत्। तथापि अप्पय्यदीक्षितस्य विषये द्रविडपुङ्गवः इत्यादि शब्दैः अप्पय्यदीक्षितं सः कथयति। सर्वत्र तस्य टीका उचिता इति न भाति। पुरतो हरिणाक्षीणां एष पुष्पायुधीयति इति अप्पय्यदीक्षितस्य श्लोकः तत्र चित्रमीमांसायां दृश्यमानः। तत्र जगन्नाथः खण्डने वदति, चित्रमीमांसाखण्डने पुरतः इति अपशब्दः, पुरः पुरस्तात् इत्येव प्रयोक्तव्यं, पुरतः इति शब्दः नास्ति। अत एव जगन्नाथः एवं वदति। कालिदासस्य प्रयोगं पश्यन्तु। अमुं पुरः पश्यसि देवदारुं पुत्रीकृतोऽसौ वृषभध्वजेन इति रघुवंशे। अमुं पुरः पश्यसि, इन् फ्रण्ट् आफ् इत्यर्थे पुरः इत्येव प्रयोक्तव्यं, न पुरतः इति। तदुपरि नागेशभट्टः लिखति, इदं चिन्त्यं पुरतः इति अव्ययस्यापि अभ्युपगमात्। अत एव कालिदासः स्वयं प्रयुक्त, कालिदासस्य अन्यदुदाहरणं दर्शयति। इयञ्च तेन्या पुरतो विडम्बना, कुमारसम्भवे। रघुवंशस्य उदाहरणं जगन्नाथेन दत्तम्। अमुं पुरः पश्यसि देवदारुं, कुमारसम्भवे पश्यन्तु। इयञ्च ते अन्या पुरतो विडम्बना यदूढया वारणराजहर्यया विलोक्य वृद्धोक्षमधिष्ठितं त्वया महाजनः स्मेरमुखो भविष्यति इति कालिदासस्य उदाहरणं वर्तते। अतः पुरतः इत्यपि युक्तमेव। अप्पय्यदीक्षितैः यत् प्रयुक्तं तत् साधु इति नागेशभट्टः लिखति। अयं वदति जगन्नाथः, सूक्ष्मं विभाव्य मयका समुदीरितानाम् अप्पय्यदीक्षितकृतौ इह दूषणानां निर्मत्सरो यदि समुद्धरणं विदध्यात् तस्याहम् उज्ज्वलमतेः चरणौ वहामि। तस्य चरणौ शिरसा वहामि। यदि कश्चित् मया उक्तानां दोषाणां समुद्धरणं विदध्यात् इति वदति, स्वयं वदति। सूक्ष्मं विभाव्य मयका, मयका मया इत्यर्थः। अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रेण अकच् इति आदेशे कृते तत्र मयका इति रूपं भवति। अहकम्, अहम् इत्यस्य अहकम् इति रूपं भवति। सूक्ष्मं विभाव्य मयका समुदीरितानाम् अप्पय्यदीक्षितकृतौ इह दूषणानां निर्मत्सरो यदि समुद्धरणं विदध्यात् तस्याहम् उज्ज्वलमतेः चरणौ वहामि इति सः स्वयं वदति। किन्तु सर्वेषां पूर्वग्रहः इति वर्तते। अतः कारणात् अप्पय्यदीक्षितविषये, भट्टोजीदीक्षितविषये तेन
ये दोषाः दर्शिताः ते सर्वे युक्ताः इति वक्तुं न शक्नुमः। तथापि तस्य पाण्डित्यं वन्दनीयं तद्वर्तते एव। एतादृशस्य पण्डितराजस्य जगन्नाथस्य विषये भाषणं कर्तुं महान् प्रमोदः। तत्रापि देवभाषायाम् अस्माभिः बहूनि वर्षाणि देवभाषायाः अध्ययनाय व्यतीतानि उपयुक्तानि। यस्याः आराधनाय सर्वमपि आयुः व्ययितं तस्याः प्रयोगाय अवकाशः एव नास्ति। बहवः आह्वयन्ति भाषणं कर्तुम्, आङ्ग्लभाषायां वक्तव्यं, कन्नडभाषायां वक्तव्यं, हिन्दीभाषायां वक्तव्यम् इति। ब्रूमः सर्वभाषा सरस्वती इति अभ्युपगच्छामः, किन्तु यस्याः अधिगमनाय महान् प्रयासः कृतः तस्याः प्रयोगे अवकाशः नास्ति इति दुःखायते चेतः। तस्य दुःखस्य किञ्चित् अपहरणम् एतादृशसन्दर्भेषु भवति। अतः एतादृश संस्कृतसप्ताहसन्दर्भे अवकाशं दत्तवद्भ्यः संस्कृतभारतीकार्यकर्तृभ्यः विशेषतः प्रतिभा भगिन्यै मदीयान् नमस्कारान् साष्टाङ्गान् समर्प्य अहं विरमामि। अस्तु सर्वेषां शिवम्, अस्तु सर्वेषां शुभम्। बहवः धन्यवादाः महोदय, वयं तु कृतज्ञाः स्मः। इदानीं सन्ध्या भगिनी कृपया धन्यवादसमर्पणं करोतु इति प्रार्थयामि। नमः सर्वेभ्यः। अद्यतनकार्यक्रमे धन्यवाद समर्पयितुम् अवसरः लब्धः, अतः अहम् आत्मानं धन्यं मन्ये। मधुरेण समापयेत् इति उक्तिः वर्तते, किन्तु अयं कार्यक्रमः अन्तर्जालीयः, मधुरवितरणं तु न शक्यते। तथापि अन्ते मधुरैः वचनैः संस्कृतभारती बनशङ्करी भागतः सर्वेभ्यः अपि धन्यवादान् समर्पयितुम् इच्छामि। प्रथमतया पण्डितराज जगन्नाथस्य विषये अद्भुतरूपेण विचारान् प्रस्तुतवते अस्माभिः सह विद्यमानाय पण्डितराज HV नागराज महोदयाय धन्यवादान् समर्पयामि। अनन्तरं किరణ್ भट् महोदयः HV नागराज महोदयस्य परिचयं कृतवान्, उत्तमचित्रणं दत्तवान्, तस्य कृते अपि धन्यवादं समर्पयामि। अन्ते मैसूरुनगरस्य संस्कृतभारत्याः कार्यकर्तारः, एतेषां कारणतः एव कार्यक्रमः सुष्ठुरूपेण प्रसारितः। कार्यक्रमस्य साफल्यार्थं श्रमं कृतवन्तः सन्ति। तेभ्यः सर्वेभ्यः अपि धन्यवादान् समर्पयामि। इदानीं मङ्गलाचरणं कुर्मः। कार्यक्रमस्य शान्तिमन्त्रं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे पश्यन्तु कश्चित् दुःखभाग् भवेत्। शान्ति शान्तिः।